अस्य श्रीकिरातवाराहिस्तोत्रमहामन्त्रस्य दूर्वासो भगवान् ऋषिः अनुष्टुप्छन्दः। श्रीकिरातवाराहि मुद्रारूपिणी देवता। हुं बीजं रं शक्तिः क्लीं कीलकं मम सर्वशत्रुक्षयार्थं। श्रीकिरातवाराहिस्तोत्रजपे विनियोगः। उग्ररूपं महादेवीं शत्रुनाशानतत्परां क्रूरां किरातवाराहिं वन्देऽहं कार्यसिद्धये। स्वापहीनां मदालस्यामप्रमत्तामतमसीं दंष्ट्राकराळवदनां विकृतास्यं महारवाम् ऊर्ध्वकेशीमुग्रधरां सोमसूर्याग्निलोचनां लोचाग्निस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्ती मट्टहासैर्मुहुर्मुहुः। खड्गं च मुसलं चैव पाशं शोणितपात्रकं दधतीं पञ्चशाक्यैः स्वै स्वर्णाभरणभूषितां गुञ्जामालां शङ्खमालां नानारत्नविभूषितां वैरिपत्नीकण्ठसूत्राच्छेदनक्षुररूपिणीं क्रोधोत्ततां प्रजाहन्तृक्षुरिक्येव स्थितां सदा जितरम्भोरुयुगळां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्याकण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपो गोकण्ठमिव शार्दूलो गजकण्ठं यताहरिः कपोतायश्च वाराही पतत्यः शनया रिपौ सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधिविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्तीं भक्षयामि तपः साधकते रिपून् तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगसृङ्माससमेदोऽस्ति मज्जा शुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रोरचिरात्मत्प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराही कुरु नाशनं पातुमिच्छामि वाराही देवी त्वं रिपुकर्मतः मारयाशु महादेवी तत्कथां तेन कर्मणा आपदः शत्रुभूताय ग्रहोत्तराजकाश्चयाः नानाविधाश्च वाराही स्तम्भयाशु निरन्तरं शत्रुग्रामगृहान् देशान् राष्ट्रानपि च सर्वदा उच्चाटयाशु वाराही वृकवत्प्रमथाशु तान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परं विद्वेषया महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपवस्तथा विद्वेषणं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराही भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसला शत्रून् अशने पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु शकलीकृतान् हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे सिंहदंष्ट्रैपादनकैर्हत्वा शत्रून् सुदुःसहान् पादैर्निपीड्य शत्रूणां गात्राणि महिषो यताम् तांस्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना किमुक्तैर्बहुभिर्वाक्यैरचिराच्छत्रुनाशनां कुरु वश्यं कुरु वाराही भक्तवत्सले
एतत्किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये ताक्ष्यरूढं सुवर्णाभां जपेत् तेषां न संशयः अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्यायेत् जपेत् देवीमाकर्षणफलं लभेत् अश्वारूढं रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेत् जपेत् देवीं जनवश्यमाप्नुयात् दंशादृतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेत् देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभा। इति श्रीकिरातवाराहि स्तोत्रं सम्पूर्णम्। श्रीजगदम्बार्पणमस्तु।